येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवं यस् सो वयम् आरम्भं कुर्मः एकनिमेषः मम एकनिमेषः अहं स्क्रीन् शेर् करोमि तदर्थमेव प्रयत्नं कुर्वन् अस्मि एकनिमेषः हा तर्हि ह्यः वयं कियत् पर्यन्तं दृष्टवन्तः ऋद्वगसिन्वन्ते पूर्वपदस्य च ऋद्वगसिन्वन्ते पूर्वपदस्य च किं सूत्रमासीत् चटकायां न चट्कायां न हृद्भगसिन्ध्वन्ते पूर्वपदस्य च इति सूत्रमस्ति अत्र द्वित्रिजनाः अहं पश्यामि अश्विनी भवती अत्र अस्ति इति दृश्यते अश्विनी देशपाण्डे शैलजा भवतः द्वयोः कृते एका सूचना अस्ति इदं वस्तुतः फ्री वर्षन् मध्ये अस्माकम् एतत् चलति तेन कारणेन निरञ्जन भवान् तद् किञ्चित् आफ् करोतु आरम्भं कुर्मः चटकायाः ऐरक् इति सूत्रं किं सूत्रमस्ति चटकायाः ऐरक् इति सूत्रं तत्र एकनिमेषः अहं तं सूत्रम् अन्विषन् अस्मि ऋभगसिन्ध्वन्ते पूर्वपदस्य च इति सूत्रम् अभवत् तदनन्तरं सूत्रम् अनन्तरं पश्यामः चटकायाः ऐरक् इति चटका इति शब्दः चटकायाः ऐरक् इति अस्ति तत्र चटकायाः ऐरक् इत्यत्र किं भवति तत्र चटकायाः ऐरक् इति द्विपदं सूत्रं द्विपदं सूत्रं चटकायाः ऐरक् इति तत्र किं किं करोति तत्र एवमस्ति तस्यापत्यम् इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि अनुवर्तते तेन सह तत्र एक वार्तिकमपि अस्ति चटकादिति वाच्यम् इति तदपि योजयित्वा अस्माभिः पठनीयं चटकादिति वाच्यम् इति चटकायाः ऐरक् इति चटकाया इति अर्थात् उभयत्रापि भवति इत्यर्थः तस्य यत् लिङ्गविशिष्टपरिभाषया स्त्रिया अपि ग्रहणम् इति अस्ति अर्थात् तत्र उभयस्यापि ग्रहणमस्ति किमस्ति प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति एक परिभाषा अस्ति प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति स्वीकृत्य तत्र किमस्ति उभयोरपि अर्थात् चटकायाः इति शब्दात् चटका इति स्त्रीलिङ्गशब्दात् ऐरक् भवति चटकादपि वाच्यम् इति वार्तिककारः वदति चटकादपि वाच्यम् इत्युक्ते पुल्लिङ्गादपि भवति इत्यर्थः चटकात् इत्यपि वाच्यम् इत्यर्थः तत्र इत्युक्ते उभयोरपि ग्रहणं वस्तुतः तस्य आशयः कः इत्युक्ते चटकादिति करोति चेत् चटकायाः अपि इति ग्रहणं भवति वस्तुतः तदेव तस्य कथनस्य आशयः तस्य पुल्लिङ्गवाची चटकशब्दस्यापि किं पुल्लिङ्गवाची चटकशब्दस्यापि ऐरक् प्रत्ययः कृतः इत्यर्थः चटकाय इति स्त्रीलिङ्गात् सूत्रयुक्तं वार्तिककारेण चटकादिति वाच्यम् इत्युक्ते चटकादिति पुल्लिङ्गशब्दः चटकाय इति स्त्रीलिङ्गशब्दः तर्हि उभयोरपि तेन कारणेन तत्र विवरणं करोति चटकस्य चटकायाः वा अपत्यं चाटकैरः इति अपत्यं विशिष्टपदमस्ति वयम् एतादृशशब्दानां सामान्यतः लोके अधिकप्रयोगः न भवति तर्हि चटकस्य चटकायाः
वा अपत्यं चाटकैरः इति। चटक इति एकः लघुपक्षिविशेषः। चटका एक गीतमपि अस्ति, चटका चटकारे चटका इति। तत्र चटका चटका शब्दात् अपत्ये ऐरक् प्रत्ययः स्यात् इत्यर्थः। प्रत्ययः अपि किञ्चित् भिन्नः। इदानीं पर्यन्तम् एषः प्रत्ययः न आगतः। ऐरक् इति प्रत्ययः। कः प्रत्ययः? ऐरक्। ऐरक् प्रत्ययः। तर्हि चटकस्य चटकायाः वा अपत्यं चाटकैरः इति। कथं भवति प्रक्रिया? चटकशब्दः, मूलशब्दः चटकशब्दः, चटकस्य वा चटकायाः वा अपत्यं पुमान् इति। तत्र मूलशब्दः चटका इति, तत्र तस्य ऐर इति ऐर आदेशः। चटकशब्दः वा भवतु चटकाशब्दः वा भवतु, यदि चटका इति भवति चेदपि भवति, चटक इति भवति चेदपि भवति। कारणं पुनः ऐरक् इति आदेशः प्रत्ययः। तर्हि चटक ऐर, चटक ऐर, अकारस्य वा लोपः। यदि भवन्तः चटक इति ह्रस्वान्तं स्वीकरोति, पुल्लिङ्गं स्वीकरोति चेत् अकारस्य लोपः। यदि चटका इति दीर्घान्तं स्वीकरोति, स्त्रीलिङ्गं स्वीकरोति चेत् आकारस्य लोपः। अर्थात् तस्य अन्तिमवर्णः उभयत्रापि भवति खलु। चटका इति स्त्रीलिङ्गं स्वीकरोति चेत् चटक आकारः, चटका इति ह्रस्वाकारान्तं स्वीकरोति चेत् चटक इति उभयता भवति। तर्हि तर्हि उभयता भवति। तर्हि चटक इति अभवत्। तर्हि चटक अकारलोपे चटक ऐर, चटक ऐर, चटकै चटकैर चटकै चटकैर चटकैर। ऐरक् अस्ति, ऐरक् अस्ति इति ककारः इत् अस्ति, ककारः इत् अस्ति इति कृत्वा तत्र किं भवति? कित् अस्ति। कित् अस्ति चेत् तत्र किं भवति? आदिवृद्धिः भवति। आदिवृद्धिः भवति। आदिवृद्धिः भवति चेत् किम्? आदिवृद्धिः भवति तर्हि तत्र किं भवति? चाटकैर, चाटकैर इति रूपं भवति। चाटकैर, चाटकैर इति भवति। चाटकैर, चाटकैरः इति रूपं भवति। चाटकैरः, चाटकैरः इति रूपं भवति। रैट्? अग्रे गच्छामः। तर्हि चटकस्य वा चटकायाः वा अपत्यं चाटकैरः इति। चाटकैर इति भवति। अग्रे गच्छामः वयम्। अग्रिमं तत्र अस्ति एकं वार्तिकमस्ति। स्त्रियाम् अपत्ये लुक् वक्तव्यः इति। तयोरेव स्त्री अपत्यं भवति। इत्युक्ते इदानीं चटकस्य चटकायाः वा अपत्यं पुमान् अस्ति। एषः चाटकैरः। अपत्यं पुल्लिङ्गे अस्ति। चटकस्य वा चटकायाः वा अपत्यं पुमान् चाटकैरः। परन्तु यदि स्त्री अपत्यम् अस्ति इति चिन्तयतु। चटकायाः चटकस्य वा अपत्यं स्त्री इति अस्ति। अपत्यं स्त्री इति अस्ति चेत् तत्र किं भवति? तत्र ऐरक् इति प्रत्ययस्य लुक् लोपः भवति। स्त्रियाम् अपत्ये लुक् वक्तव्यः इति। स्त्रियां स्त्रीलिङ्गात् स्त्रियां किं भवति? स्त्रियाम् अपत्ये लुक् वक्तव्यः। वार्तिकस्य अर्थः स्पष्टः। अर्थात् चटका अथवा चटकायाः अपत्यं पुम् इति वदति चेत् ऐरक् प्रत्ययः भवति। यदि चटकस्य वा चटकायाः वा अपत्यं स्त्री इति वदति चेत्, इति विवक्षा अस्ति चेत् तत्र किं भवति? तत्र ऐरक् इति प्रत्ययस्य लुक् लोपः भवति। लुक् लोपः भवति। तर्हि किं रूपं भवति? तत्र अजातित्वा टाप्। यदा पश्यतु, चटका इति शब्दः। चटका शब्दात् अपत्यार्थे ऐरक् प्रत्ययः भवति। परन्तु यदि स्त्री विवक्षा भवति, यत्र स्त्री विवक्षा भवति चेत् चटका शब्दात् किं भवति? चटका शब्दात्
अथवा चटकशब्दात् ऐरक् प्रत्ययस्य लोपः भवति, लुक् लोपः भवति। तर्हि पुनः चटक इत्येव अवशिष्यते, चटक इत्येव अवशिष्यते। तर्हि पुनः अचादित्वात् टाप्, टाप् प्रत्ययः भवति। टाप् प्रत्ययः भवति चेत् टकारपकारयोः लोपे चटका इति रूपं भवति। टाप् इति स्त्रीप्रत्ययः। तर्हि चटका, चटक, टाप्, चटक आ, यस्य इति चेत् पुनः अकारलोपः चटका इति रूपं। स्त्रीलिङ्गे चटका, चटकस्य, चटकस्य वा चटकायाः वा अपत्यं स्त्री इति चटका, चटकस्य वा चटकायाः वा अपत्यं पुमान् चाटकैरः, अपत्यं पुमान् चाटकैरः इति रूपद्वयम्। इति चाटकैरः इति किं वदामः, पुमान्, चाटका इति स्त्री इति अर्थः। तर्हि चटका इति शब्दं वयं श्रुतवन्तः। तत्र चाटकैरः इति शब्दः तु कदाचित् नवीनः शब्दः स्यात्, एवमस्ति। अग्रे गच्छामः। गोधाया ठक् इति सूत्रम्। गोधायाः ठक्, गोधायाः ठक्, गोधा इति शब्दः। गोधा इति किमस्ति, एकः प्राणिविशेषः अपि अस्ति गोधा। तत्र गोधायाः ठक् इति प्रत्ययः अस्ति। गोधायाः अपत्यम् इत्यर्थे गोधायाः अपत्यं गौधेरः, गोधायाः अपत्यं गौधेरः इति भवति। ठक् इति प्रत्ययः, ठक्, ककारः इत् भवति, ढ्र इति अवशिष्यते। गोधा ढक्, गोधा ढ्र, तत्र ढ इत्यस्य स्थाने एय आदेशः, आयनेयीनीयानां घटकचकां प्रत्ययादीनां। तर्हि गोधा एय, गोधा, गोधा एय, ढ्र इत्यस्य र अवशिष्यते तत्र र, तो किं भवति रूपं, गोधा एय र, गोधा एय र। यस्य इति च इति आकारलोपः। तर्हि गोध एय, गोध एय र। अग्रिमं सूत्रं भवन्तः जानन्ति, वयम् इतः पूर्वमपि तद् दृष्टवन्तः। लोपोर्व्योर्वलि इति सूत्रं, लोपोर्व्योर्वलि इति सूत्रं। लोपोर्व्योर्वलि इति सूत्रेण वलादिप्रत्यये परे किं भवति, अङ्कस्य यवयोः लोपः भवति। तत्र एय, एय इत्यस्य यकारस्य लोपः भवति। किं भवति, यकारलोपः। सूत्रं लोपोर्व्योर्वलि इति यकारलोपः। सो ठक् प्रत्ययः, ककारस्य इत्, अनन्तरं तत्र किं भवति, ठकारस्य आदेशः, लोपोर्व्योर्वलि इति यकारस्य लोपः। तर्हि किं किम् अवशिष्यते, गोध ए र, गोध ए र। इदानीं कित् अस्ति प्रत्ययः, कित् प्रत्ययः अस्ति इति कृत्वा आदिवृद्धि, आदिवृद्धिः भवति चेत् गौध, गौध एर, गौध ए र इति गौधेर इति रूपं भवति, गौधेर इति रूपं भवति तत्र। गौधेर इति, गौधेरः इत्युक्ते गोधा, गोधायाः, गोधायाः अपत्यम् इति, गोधायाः अपत्यम् इत्यर्थे किं भवति, गौधेरः इति भवति तत्र। अनन्तरं गौधेरः इति भवति। अयं शब्दः गोधा इति शब्दः, गोधा इति शब्दः शुभ्रादिगणेपि पठितः शब्दः एषः। गोधा शब्दः शुभ्रादिगणे अपि पठितः। शुभ्रादिगणे पठितः इति कृत्वा तत्र ठक् प्रत्ययः भवति।
ठक् प्रत्ययः भवति। अत्र ढक् प्रत्ययः उक्तः, तत्र ढक् प्रत्ययः भवति। तर्हि ढक् प्रत्ययः भवति चेत् किं भवति? तत्र ठक् प्रत्ययस्य स्थाने एय आदेशः भवति। अन्य सर्वप्रक्रिया समाना। गोधा ठक् प्रत्ययस्य स्थाने एय, तो गोधा एय आदिवृद्धि, गौधा एय यस्य इति च इति अकारलोपः, गौध एय गौधेय इति रूपं भवति। गौधेयः इति रूपं, गौधेयः इति तद् भवति इति एकः विषयः। तर्हि तत्र रूपद्वयम् अभवत्। इदानीं गोधायाः अपत्यं, गोधायाः अपत्यं गौधेरः अपि अस्ति, गौधेयः अपि अस्ति। इतोपि गौधारः इत्यपि रूपमस्ति, तदग्रे पश्यामः। गौधेरः गौधेयः इति रूपद्वयं, गोधा इति। तर्हि अग्रे अग्रिमं सूत्रं पश्यामः। आरगुदीचाम् इति, आरगुदीचाम् इति सूत्रम्। आरगुदीचाम् इति आरक् उदीचाम् इति द्विपदं सूत्रम्। किं किमस्ति? आरक् उदीचाम् इति। तत्र एवमस्ति, तत्र कुत्रचित् केषुचित् उदीच प्रदेशेषु, कुत्रचित् प्रदेशेषु किमस्ति? तत्र उदीचाम्, उदीचाम् इत्युक्ते उदीच्य, उदीच्य प्रदेशः दिशावाचकशब्दः। प्राच्य उदीचां पृच्छामि किञ्चित् किञ्चित् प्रतीच उदीच इति वस्तुतः अहं चिन्तयामि, मम तावत् स्मरणं नास्ति, उत्तरभागः स्यात्। उदीच्य इति तस्य तत्रत्य आचार्याणां मते, उदीच्य प्रदेशस्य आचार्याणां मते किं भवति? तत्र गोधा शब्दात् किं भवति? गोधा शब्दात् आरक् इति प्रत्ययः। तर्हि किं किं पूर्वसूत्रेण एकत्र ढक् उक्तम् अस्माभिः, तदनन्तरं ढक् प्रत्ययः उक्तः, परन्तु कस्मिंश्चित् प्रदेशे पश्यतु, पाणिनेः असामान्य विवरणं किमर्थम् इत्युक्ते, लघु लघु प्रदेशे अपि वयं शब्दानां विषये सूक्ष्म अध्ययनस्य अत्यन्तं महत्वपूर्ण भागः एषः। गोधा इति एकः प्राणिविशेषः भवति, तस्य प्रदेशस्य चतुर्षु भागेषु तस्य कथं तस्य अपत्यस्य विवरणं करोति इति कथं सङ्गृहीतवान्। वस्तुतः शब्दसङ्ग्रहणं नाम महत् कौशलं। तर्हि यस्मिन् कालखण्डे तस्य कापि सुविधा एव नासीत्, तर्हि एतत् सर्वं कियत् एक व्यक्तिविशेषस्य जीवनस्य पूर्णसमर्पणं स्यात् एतस्य, अन्यथा एतत् कर्तुं न शक्नोति। केवलं वयं तु महदा कष्टेन एकं वाक्यम् अथवा एकवर्गम् एकघण्टां शृणुमः, तदेव महदा कष्टेन। परन्तु पश्यतु, एकः जीवनमेव एतादृश शब्दसङ्ग्रहणकार्याय एकजीवनमेव तत्र दत्तमस्ति। तदेव पश्यतु, गौधारः गौधेयः इदानीं नवीनशब्दः गौधारः इत्यपि प्रयोगः अस्ति। गौधारः पश्यतु, तत्र गौधारः इति तत्र शब्दः, गौधारः इति रूपं पश्यामः। तदनन्तरं तत्र रकासिद्धे आकार उच्चारणम् अन्यतः विधानार्थम् इति तत्र किञ्चित् विवरणमस्ति, तदनन्तरं करिष्यामि। तत्र किमस्ति? आरक् इति उक्तं। तर्हि गोधा, तत्र किञ्चित् अनुवृत्तिः अस्ति, तस्यापत्यम् इति अनुवर्तते तत्र। अनन्तरं गोधायाः इति पूर्वसूत्रात् अनुवर्तते, गोधायाः इति पूर्वसूत्रात् अनुवर्तते, तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात्। तत्र पश्यतु, तर्हि गोधा किं भवति? गोधा आरक्, गोधा आरक् कथं भवति प्रक्रिया? एकवारं पश्यतु। गोधा आरक्, गोधा आरक् आदिवृद्धि, गौधा आरक्
ककारस्य लोपः इति कृत्वा आदिवृद्धि गौधा आर गौधा आर गौधारः इति रूपं भवति। तत्र गौधारः इति रूपं भवति। रके सिद्धे आकारोच्चारणम् अन्यतो विधानार्थम् इति उक्तं। तत्र तत्र किमस्ति, रका सिद्धे अर्थात् इदं सूत्रमस्ति, पूर्वसूत्रस्य किञ्चित् विस्तारः अस्ति अस्मिन् सूत्रे। तेन तत्र पूर्वसूत्रस्यैव विस्तारः, शब्दः तु गोधा एव अस्ति, गोधायाः अपरः एवमस्ति, अर्थात् तत्र किमस्ति, तत्र आशयः एषः अस्ति, गौधार इति भवति, गौधार। रके सिद्धे आकारोच्चारणम् अन्यतो विधानार्थम् इति तत्र कश्चन विषयः उक्तः। तत्र केवलं रक् प्रत्ययः यदि उच्यते आकारग्रहणं न कृत्वा रका इति तत्र रका सिद्धे आ इति आवश्यकता नासीत्, रक् इत्येव वदति चेदपि तत्र रूपप्राप्तिः भवति इति अस्ति, तर्हि पुनः प्रत्यये आकारोच्चारणं किमर्थम् इति एकः प्रश्नः। रका सिद्धे रक् प्रत्ययस्य प्रत्ययेन अभीष्ट सिद्धि भवति, तर्हि आकारण उच्चारणं किमर्थम् इति तत्र पृष्टवान् सः। तस्य उत्तरमस्ति अन्यतो विधानार्थम् इति। तस्य प्रश्नः अस्ति अन्यतो विधानार्थम् इत्युक्ते तत्र आकारग्रहणं व्यर्थो भूत्वा तत्र किम् अर्थं ददाति इति चेत् आकार उच्चारणम् अन्यतो विधानार्थम् इति। अन्यतो विधानार्थम् इत्युक्ते अन्य शब्देभ्यः अपि आरक् प्रत्यय विधानार्थं तत्र आ इति शब्दस्य योगः इति आचार्यस्य विवरणमस्ति। तत्र आचार्यस्य विवरणमस्ति तत्र रका सिद्धे रक् इति भागेन आरक् इत्यस्मात् रक् इति भागेनैव तत्र सिद्धे पुनः प्रत्यये आकारोच्चारणं किमर्थम् इति तत्र प्रश्नः। तत्र आरक् इत्यस्य स्थाने रक् इति वदति चेदपि तत् कार्यं भवति स्म, तर्हि किमर्थम् अत्र आकारोच्चारणं प्रत्यये इति तस्य उत्तरम् अन्यतो विधानार्थम् इति। अन्यतो विधानार्थम् इति अर्थात् अन्य शब्देभ्यः अपि तस्य विधानं भवतु इति कृत्वा तत्र एतद् उक्तम् इत्यर्थः। तत्र तर्हि आकारः व्यर्थः भूत्वा किं स्थापयति, अन्य शब्देभ्यः अपि अर्थात् केवलं गोधा इति शब्दात् नास्ति, अन्य शब्देभ्यः अपि आरक् प्रत्ययः भवति इति आचार्यस्य विवरणमस्ति एतत्। तस्मात् एतद् विवरणं स्वीकृत्य क्वचित् विधानार्थम् इत्यर्थः। कुत्रचित् तस्मात् तत्र बालमनोरमां पश्यतु, पश्यतु बालमनोरमायां पश्यतु, अन्यथा इति पश्यतु, आरगुदीचाम् आकारान्तात् अन्यत् अदन्तम्। अत्र अन्यत् शब्दस्य विवरणं करोति। अन्यत् इत्युक्ते किम्, अन्यतो विधानार्थम् इति उक्तम्। अन्यत् इत्युक्ते किम्, आकारान्तात् अन्यत् अर्थात् आकारान्तात् अन्यत् अदन्तम्, तस्मादपि क्वचित् विधानार्थम् इत्यर्थः। अर्थात् कुत्रचित् तस्य विधानं भवतु इति कृत्वा तत्र एवं दर्शितं। पश्यतु, आकारान्तात् अन्यत् अदन्तं तस्मादपि क्वचित् विधानार्थम् इत्यर्थः। कुत्रचित् एतदपि भवतु इति कृत्वा तदर्थं तत्र एतस्य शब्दस्य प्रयोगः इति। तर्हि तत्र तदाधारेण किं रूपमस्ति, जडस्य अपत्यम् इति जाडारः, पण्डस्य अपत्यम् इति पाण्डारः इति रूपद्वयं तत्र तद्दर्शयितुम् उक्तवान्। यदा जड इत्युक्ते जडो नाम
कश्चन जडः नाम किं वदामः, किं किं जडः नाम दुष्टः अर्थात् म्लेच्छः इत्यादि अर्थे जडशब्दस्य प्रयोगः भवति। तत्र जड इति शब्दः जडस्य अपत्यम्, अन्यथा जड इति मृतः अर्थः नास्ति, तत्र जड इत्यस्य मृतः इत्यर्थः, मृतस्य तु तथा नास्ति, मूर्खः इत्यर्थः। जडो नाम मूर्खः, तत्र तस्य अपत्यम् इत्यर्थे जडशब्दात् आरक् भवति, आरक् भूत्वा जाडारः इति प्रयोगः भवति। जड आर जड आर आदिवृद्धि जाड आर अनन्तरं सर्वप्रक्रियाः भवन्ति, आरक् भवति, जडा जाडारः। पण्डो नाम नपुंसकः, तत्र पण्डः नाम तस्य अपत्यं, तत्रापि एवं भिन्नार्थाः भवति। पण्डस्य तु अपत्यं तु न भवति, पण्डशब्दः तु किं भवति, कोऽपि नपुंसकम् इत्यर्थः, अन्यपुरुषात् जातः इत्यर्थः तत्र स्वीकरणीयः। बालमनोरमकारः तत्र वदति पण्डो नपुंसकः, पण्डो नाम नपुंसकः, तर्हि नपुंसकस्य कथं पुत्रः भवति, अपत्यं भवति इति संशयः। तर्हि तत्र उक्तं पण्डो नपुंसकः तस्य अपत्यं क्षेत्रजातत्वादिना इति उक्तं। क्षेत्रजातत्वादिना इत्युक्ते तत्र अन्यपुरुषात् उत्पन्नः इत्यर्थे। पण्डस्य, तर्हि तत्र पण्डस्य अपत्यं पाण्डारः इति प्रयोगः, पाण्डारः इति, पण्ड आरक्, पाण्डार इति शब्दः भवति, पाण्डार पाण्डारः इति। क्षुद्राभ्यो वा इति सूत्रम्, क्षुद्राभ्यो वा, क्षुद्राभ्यो वा, अरे भवती सिम्रान् कुत्रचित् एकत्र उपविशतु सम्यक्। क्षुद्राभ्यो वा इति अङ्गहीनाः शीलहीनाश्च क्षुद्राः ताभ्यो वा ठक् इति अस्ति। किमस्ति? अङ्गहीनाः शीलहीनाश्च क्षुद्राः ताभ्यो वा ठक् इति, अर्थात् यत्र येषाम् अङ्गहीनाः भवन्ति ते, अथवा शीलहीनाः स्वभावहीनाः ते, एतेषां क्षुद्राः इति वदन्ति। एते क्षुद्राः, तत्र सूत्रे क्षुद्रशब्दस्य विवरणं करोति आचार्यः। किमस्ति विवरणं, किं करोति? अङ्गहीनाः शीलहीनाश्च क्षुद्राः ताभ्यः वा ठक् इत्युक्ते विकल्पेन ठक् भवति, पक्षे ठक् अपि भवति, पक्षे ठक् अपि भवति, प्रत्ययद्वयं ठक् प्रत्ययः अपि विधीयते, तत्र वैकल्पिकमस्ति, तेन अन्यथा ठक् प्रत्ययः भवति इति। क्षुद्राः नाम अङ्गहीनाः शीलहीनाश्च, येषाम् अङ्गेन न्यूनता अस्ति अथवा शीलेन। चक्षुरादि कतिपय अवयव विकला इत्यर्थः। मनोरमा, मनोरमा पश्यतु पश्यतु, अङ्गहीना इत्युक्ते चक्षुरादि कतिपय अवयव विकला इत्यर्थः। चक्षुरादि कतिपय अवयव विकला इत्यर्थः। शीलहीना इत्युक्ते सद्वृत्तहीनाः इत्यर्थः। कथमस्ति? सद्वृत्तहीनाः इत्यर्थः शीलहीनाः। सो अङ्गहीनाः शीलहीनाः च क्षुद्राः। अर्थात् तत्र एवमस्ति, यथेष्ट पुरुषसञ्चारिण्य इति यावत्, तत्र एवम् अर्थः। अनियतपुंस्का अङ्गहीना वा क्षुद्राः इति भाष्यम्। अस्तु, तत् त्यजामः, अग्रे गच्छामः। तर्हि पश्यतु, अत्र काणेरः काणेयः, दासेरः दासेयः इति रूपद्वयम् उभयत्रापि। तत्र काणेरः इति शब्दः प्रथमं स्वीकुर्मः, काणेयः इति शब्दः।
तत्र कस्यचित् कर्णस्य न्यूनता भवति। कर्ण काणा इति शब्दः अङ्गहीन स्त्री इत्यर्थे काणायाः अपत्यं पुमान् इति। काणा इति काचित् अङ्गहीना महिला। काणा इति शब्दः अङ्गहीना इत्यर्थे काणा इति शब्दः। काणायाः अपत्यं पुमान्। काणायाः अपत्यं पुमान् किं भवति? काणा शब्दात् ठक् प्रत्ययः भवति। काणा ठक् ककारस्य लोपः, ककारस्य संज्ञालोपः। ककारस्य संज्ञालोपः। तर्हि आदिवृद्धि काण इति भवति। ठक् ठकारस्य स्थाने एय आदेशः। तर्हि पूर्वप्रक्रिया वयं जानीमः। काणा एय र ठ्र इति अस्ति खलु। ठ्र मध्ये ठ इति भागस्य एय आदेशः भवति। र इति तत्रैव तिष्ठति। र तर्हि काणा एय र, काणा एय र। यस्य दिज इति आकारलोपः। काणा शब्दस्य अन्तिम अकारस्य लोपः। काण एय र। सॉरी, करेक्ट। काण एय र। लोपो व्योर्वलि इति सूत्रेण तत्र यकारस्य लोपः। लोपो व्योर्वलि इति सूत्रेण यकारस्य लोपः। तर्हि काण ए र, काण ए र। काणेर, काणेरः। काणायाः अपत्यं पुमान् काणेरः। एवमेवं ढक् प्रत्ययः भवति चेत् काणेयः। तत् भवन्तः जानन्ति। काण एय, ठक् प्रत्ययस्य स्थाने एय आदेशः। काण एय आदिवृद्धि, अनन्तरम् आकारस्य लोपः। काण एय काणेय, काण एय काणेय इति भवति। काणेय, काणेय इति भवति। काणेयः इति भवति। काणेयः, काणेयः। एवं शीलहीन इत्यर्थे दासेरः दासेयः इति अस्ति। दासेरः दासेयः इति रूपद्वयम्। दास्याः किं भवति? तत्र अपत्यमस्ति। दास्याः अपत्यं शीलहीना इति। दासी इति तत्र शीलहीना इत्यर्थे। सामान्य ये गृहकार्यं करोति दासी इति, सा दासी नास्ति। अत्र शीलहीना सद्वृत्तिहीना इत्यर्थे दासी इति शब्दः। दास्याः अपत्यं, दास्याः अपत्यं पुमान्। मूलशब्दः दासी, ठक् प्रत्ययः। एवमेवं प्रक्रिया। एय र, यकारस्य लोपः। दास ए र, दासेर, दासेर, दासेर इति भवति। दासेरः इति रूपं भवति। एवं ठक् प्रत्ययः भवति चेत् दासेय इति भवति। दासेयः। ठक् प्रत्ययः भवति चेत् दासेय इति भवति। प्रक्रिया तु समानमस्ति। अहं पुनः न विवरणं करोमि। काणेयः इव दासेयः, काणेरः इव दासेरः भवन्तः कर्तुं शक्नुवन्ति। अग्रिमम् उदाहरणम्, अग्रिमं सूत्रं पितृष्वसुच्छन् इति सूत्रं। पितृष्वसुच्छन् इति सूत्रं। पितृष्वसुः छन्